ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथ श्री सौन्दर्यलहरी स्तोत्रम्। ध्यानम्। भूमौ स्खलितपादानां भूमिरेवावलम्बनम् त्वयि जातापराधानां त्वमेव शरणं शिवे। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुम् न चेदेवं देवो न खलु कुशलस्पन्दितुमपि। अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयांसं पांसुं तव चरणपङ्केरुहभवम् विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलम् वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरः संक्षोध्यैनं भजति बसितोद्धूलनविधिम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिजरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलदौ निमग्नानां दंश्रा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रातुं धातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं पुराणारी भूत्वा पुररिपुमपि क्षोभमनयत्। स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनामभ्यन्तः प्रभवति हि मोहाय महताम्। धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तः मलयमरुदायोधनरतः तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गाते लब्ध्वा जगदिदमनङ्गो विजयते। वनत्काञ्चीदामा करिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणतशरच्चन्द्रवदना धनुर्बाणान् पाशं सृणिमपि दधाना करतलैः पुरस्तादास्तां नः पुरमतितुराहो पुरुषिका। सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीप उपवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ते त्वां धन्याः कतिचन चितानन्दलहरी। महीमूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वादिष्ठाने हृदि मरुतमाकाशमुपरि। मनोऽपि भ्रूमध्ये सकलमपि बिद्ध्वा कुलपतं सहस्रारे पद्मे सह रहसि पत्या विहरसे। सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नायमहसः। अवाप्य स्वां भूमिं भुजगनिभमद्युश्च वलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी। चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः। 44 वसुदलकलाश्रत्रिवलय त्रिरेकाभिः सार्धं तव चरणकोणाः परिणताः। त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृदयः। यदा लोकौत्सुख्यात् अमरललना यान्ति मनसा तपोभिर्दुष्प्रापम् अपि गिरिशसायुज्य पदवीम्। नरं वर्षीयांसं नयनविरसं नर्म सुजडं तवापाङ्कालोके पतितमनुधावन्ति शतशः। गले त्वेनीबन्धाः कुचकलसविस्रस्तसिचया हठादृट्यत्काञ्च्यः विगलितदुकूला युवतयः। क्षितौ 56 विसमधिकपञ्चाशदुदके हुताशे 62 चतुरधिकपञ्चाशदनिले दिवि 32 मनसि च 64 मयूकास्तेषामपि उपरि तव पादाम्बुजयुगम्। शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राण स्फटिकघटिका पुस्तककरां सकृण्णत्वा नत्वा गतमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरि मधुरिणाः फणिदयः। कवीन्द्राणां चेतः कमलवनबालातपरुचिन् भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरिञ्चि प्रेयस्याः तरुणतर शृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सतां रञ्जनममी। पवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभित्वां सहजननि सञ्चिन्तयति यः। सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमला मोदमधुरैः। अनुच्छायाभिस्ते तरुणतरणे श्रीसरणिभिः दिवं सर्वामूर्वीम् अरुणिमनिमग्नां स्मरति यः। भवन्त्यस्यत्रस्य वनहरिणशालीननयनाः सहोर्वश्यावश्याः कति कति न गीर्वाणगणिकाः। मुखं बिन्दुं कृत्वा कुचयुगमदस्तस्य तददः हरार्धं ध्यायेद्यः हरमहिषिते मन्मथकलाम्। स सद्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगाम्। किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृति त्वामादत्ते हिमकरशिलामूर्तिमिव यः। स सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुश्चान्दृश्च सुखयति सुधाधारसिरया। तटिल्लेखातन्वीं तपनशशिवैश्वानरमयीं निषन्नां शन्नामपि उपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तः ददति परमानन्दलहरी। भवानि त्वं दासे मयि वितर दृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः। तदैव त्वं तस्मै दिशसि निज सायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम्। त्वया कृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोः अपरमपि शङ्के हृतमभूत्। यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटम्। जगत्सूते धाता हरिरवति रुद्रः क्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्तिरयति। सदा पूर्वः सर्वं ददितमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयो भ्रूलतिकयोः। यानां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता। तथा हि त्वत्पाद उद्वहनमणिपीठस्य निकटे स्थिता एते शश्वन् मुकुलितकरोत्तं समकुटाः। विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशः भजति धनधो याति निधनम्। वितन्त्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सती त्वत्पतिरसौ। तपोजल्पशिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्य क्रमणमशनाद्याहुतिविधिः। प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायः तव भवतु यन्मे विलसितम्। सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणीं विपद्यन्ते विश्वे विदिशधमकात्यादिविशदः। करालं यक्ष्वेलं। कबलितवधः कालकलना न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा। किरीटं वैरिञ्चं परिहर पुरः कैटबभिदः कठोरे कोटीरे स्खलसि जहि जम्भारिमकुटम्। प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तेर्विजयते। अतेहोद्भूताभिः गृणिभिरनिमाद्याभिरभितः निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः। किमाश्चर्यं तस्य त्रिनयन समृतिं तृणयदः महासंवर्ताग्निः विरचयति नीराजनविधिम्। तुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनम् स्थितस्तत्तत्सिद्धि प्रसवपरतन्त्रैः पशुपतिः। पुनस्त्वन्निर्बन्धात् अखिल पुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रम् क्षितितलमवातीतरदितम्। शिवः शक्तिः कामः क्षितिरतरविश्चीतकिरणः स्मरोऽहंसश्चक्रः तदनु च परामारहरयः। अमिहृल्लेखाभिः तिसृभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम्। स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः। भजन्ते त्वां चिन्तामणि गुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः। शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगम् तवात्मानं मन्ये भगवति नवात्मानमनघम्। अतः शेषशेषीति अयमुभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः। मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमिः त्वयि परिणतायां न हि परम्। त्वमेवे स्वात्मानं परिणमयितुं विश्ववपुषा चितानन्दाकारम् शिवयुवति भावेन बिभृशे। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरम् परं शम्भुं वन्दे परिमिलितपार्श्वं परचिताम्। यमाराध्यन् भक्त्या रविशशिशुचीनाम विषये निरालोके लोके निवसति हि बालोकभुवने। विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकम् शिवं सेवे देवीम् अपि शिवसमानव्यवसिताम्। ययोः कान्त्यायान्त्याः शशिकिरणसारूप्यसरणेः विधूतान्तर्त्वान्ता विलसति चकोरीव जगति। समुन्मीलत् संवेत्। कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम्। यदालापातश्चादश गुणितविद्यापरिणितिः यदा दत्ते दोषात् गुणमखिलमद्भ्यः पय इव। स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयाम्। यदा लोके लोकान् दहति महति क्रोधकलिते दयार्द्राया दृष्टिः शिशिरमुपचारं रशयति। तटित्वन्तं शक्त्या तिमिरपरिपन्थे स्फुरणया स्फुरन्नानारत्न आभरणपरिणतेन्द्रधनुषम्। तव श्यामं मेघं कमपि मणिपूरैकचरणम् निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम्। तवाधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम्। उभाभ्यामेताभ्याम् उदयविधिमुद्दिश्य दयया सनाताभ्यां जज्ञे जनकजननी मज्जगदितम्। गतैर्माणिक्यत्वं गगनमणिभिः सान्त्रघटितम् किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः। स नीडे यच्छायाच्चुरण च बलं चन्द्रशकलं धनुःशौनासीरम् किमिति न निबध्नाति दिशना। धनोतु ध्वान्तं नः तुलितदलितेन्दीवरवनम् घनस्निग्धश्लक्ष्णम् चिकुरणिकुरुम्बं तव शिवे। यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसः वसन्त्यस्मिन् मन्ये वलमतनवाटी विटपिना। तनोदुक्षेमं नः तव वदन सौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः। वहन्ति सिन्दूरं प्रबलकबरी भारतिमिर द्विषां वृन्दैर्बन्दी कृतमिव नवीनार्घकिरणम्। अरालै स्वाभाव्यात् अलिकलबसश्रीबिरलकैः परीतं ते वक्त्रं परिहसति पङ्केरुहरुचिम्। दरस्मेरे यस्मिन् दशनरुचि किञ्जल्करुचिरे सुगन्धौ माद्यन्ती स्मरदहनचक्षुर्मधुलिहः। ललाटं लावण्य द्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलम्। विपर्यासन्यासात् उभयमपि सम्भूय च मितः सुधालेपस्यूतिः परिणमतिराकाहिमकरः। भ्रुवौ भुग्ने किञ्चेत् भुवनभयभङ्गव्यसनिनी त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम्। धनुर्मन्ये सव्ये। तरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे। अहः सूते सव्यं तव नयनमर्कात्मकतया त्रियामां वामं ते सृजति रजनीनायकतया। तृतीया ते दृष्टिः दरदलितहेमाम्बुजरुचिः समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीम्। विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधाराधारा किमपि मधुरा भोगवतिका। अवन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते। कवीनां सन्दर्भ स्तबकमकरन्दैकरसिकम् कटाक्षव्याक्षेप भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गात् अलिकनयनं किञ्चिदरुणम्। शिवे शृङ्गाराध्रा तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती। हराहिभ्यो भीता सरसिरुह सौभाग्यजननी सखीषु स्मेराते मयि जननि दृष्टिः सकरुणा। गधे कर्णाभ्यर्णम् गरुड इव पक्ष्माणि ददति पुराम्बेतुश्चित्त प्रशमरसविद्रावणबले। इमे नेत्रे गोत्रा दरपतिकुलोत्तंसकलिके तवाकर्णाकृश्च स्मरशरविलासं कलयतः। विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्र त्रितयमिदमीशानदयिते। पुनः स्रष्टुम् देवान् गृहिण हरिरुद्रानुपरतान् रजः सत्त्वं बिभ्रत् तम इति गुणानां त्रयमिव। पवित्रीकर्तुम् नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवल श्यामरुचिभिः। नतः शोनो गङ्गा तपनतनयेति ध्रुवममुम् त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनगम्। निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधरराजन्यतनये। त्वदुन्मेषाज्जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्गे परिहृतनिमेषास्तव दृशः। तवापर्णे कर्णे जपनयनपैशून्यचकिता निलीयन्ते तोये नियतमनिमेषाशपरिकाः। इयं च श्रीर्बद्ध चतपुटकवाटं कुवलयम् जहाति प्रत्यूषे निशि च विघटय्य प्रविशति। दृशाद्रागीयस्या दरदलितनीलोत्पलरुचा दवीयांसं दीनं स्नपय कृपया मामपि शिवे। अनेनायं धन्यः भवति न च ते हानिरियता। वने वा हर्म्ये वा समकरनिपातो हिमकरः। अरालं ते पाली युगलमगराजन्यतनये न केशामाधत्ते कुसुमशरकोदण्डकुतुकम्। तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गो दिशति चरसन्धानदिशनाम्। पुरद्गण्डाभोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम्। यमारुह्य दृह्यति अवनिरतमर्केन्तुचरणम् महावीरो मारः प्रमथपतये सज्जितवते। सरस्वत्या सूक्तिः अमृतलहरी कौशलहरिः पिबन्त्या शर्वाणी श्रवणचुलुकाभ्यामविरलम्। चमत्कारश्लाघा चलितशिरसः कुण्डलगणो जनत्कारैस्तारैः प्रतिवचनमाचश्चैव ते। असौ नासावंशः तुहिनगिरिवंशध्वजपटी द्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि समुक्तामणिधरः। प्रकृत्या रत्याः तव सुदति दन्तच्छदरुचेः प्रवक्ष्ये सादृश्यम् जनयतु फलं विद्रुमलता। न बिम्बं तद्बिम्ब प्रतिफलनरागातरुणितम् तुलामद्यारोढुम् कथमिव विलज्जेत कलया। मितज्योत्स्नाजालम् तव वदन चन्द्रस्य पिबतां चकोराणामासीत् अतिरसतया चञ्चुजडिमा। अतस्ते शीतांशोः अमृतलहरीमाम्लरुचयः पिबन्ति स्वच्छन्दम् निशि निशि भृशं काञ्चिगतिया। अविश्रान्तं पत्युर्गुणगणकथां रेडनजपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा। यदग्रासीनायाः स्फटिकदृशदच्छच्छ विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। रणे जित्वा दैत्यान् अपहृतशिरस्त्रैक्वचिभिः निवृत्तै चण्डांश त्रिपुरहरनिर्माल्य विमुखैः विशाकेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकला विलीयन्ते मातः तव वदनताम्बूलकबला। विपञ्च्या गायन्ति विविधमपदानं पशुपतेः द्वयारब्धे वक्तुम् चलितशिरसा साधुवचने दधीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणी निचुलयति चोलेन निभृतम्। कराग्रेण स्पृश्यम् तुहिनगिरिणा वत्सलतया गिरीशेनोतस्तं मुहुरदरपानाकुलतया करग्राह्यं शम्भोः मुकुमुकुरवृन्तं गिरिसुते कथं कारं ब्रूमः तव चुबुकमौपम्यरहितम्। भुजाश्लेषान्नित्यं पुरदमयितुः कण्टकवती तव ग्रीवा दत्ते मुखकमलनालश्रियमियम् स्वतश्वेताकाल अगुरुबहुल जम्बालमलिना मृणालीलालित्यं वहति यतदोहारलतिका। गले रेकास्तिस्रः गतिगमकगीतैकनिपुणे विवाहव्यानद्ध प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नाना विधमधुररागाकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते। मृणाली मृद्वीनां तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिज भवस्तौति वदनैः। नखेभ्यः सन्त्रस्यन् प्रथममदनात् चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया। नखानामुद्योतैः नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमुमे। कयाचिद्वा साम्यं भजतु कलया हन्त कमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचनम्। समं देवि स्कन्द द्विपवदनपीतं स्तनयुगं तवेदं न खेदं हरतु सततं प्रस्नुतमुखम्। यदा लोक्याशङ्का कुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन जडिति। अमूते वक्षोजौ अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दः नगपतिपताके मनसि नः। पिबन्तौ तौ यस्मात् अविदितवधू सङ्गरसिकौ कुमारावध्यापि विरतवदन क्रौञ्चदलनौ। अहत्यम्बस्तम्बेर् प्रकृतिभिः समारब्धां मुक्ताम् अनिबिरमलां हारलतिकां कुचाभोगो बिम्ब अधररुचिभिरन्तशबलितां प्रतापव्यामिश्रां पुरधमयितुः कीर्तिमिव ते। तव स्तन्यं मन्ये धरणिधर कन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव। दयावत्या दत्तं द्रविडशिशुरा स्वाध्य तव यत् कवीनां प्रौढानाम् अजनिकमनीय कवयिता। हरक्रोधज्वाला बलिभिरवलीढेन वपुषा गभीरे तेनाभि सरसि कृतसङ्गो मनसि जः। समुत्तस्थौ तस्मात् अचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति। यदेतत्कालिन्दी तनुतरतरङ्गाकृति शिवे कृशे मध्ये किञ्चित् जननि तव यद्भाति सुधियाम् विमर्दात् अन्योन्यम् कुचकलशयोरन्तर्गतम् तनूभूतं व्योम प्रविशदिव नाभिं कुहरिणीम्। स्थिरो गङ्गावर्तः स्तनमुकुलरोमावलिलता कलावालं कुण्डम् कुसुमशरतेजोहुतभुजः रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेः गिरिशनयनानां विजयते। निसर्गक्षीणस्य स्तनतटपरेण क्लमजुषोः नमन्मूर्तेर्नारी तिलकशनकैसृट्यत इव चिरं ते मध्यस्य त्रुटिततटिनी तीरतरुणा समावस्थास्तेम्नः भवतु कुशलं शैलतनये। कुचौ सद्यस्विद्य तटघटितकूर्पासभिदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयताम् तव त्रातुं भङ्गात् अलमिति वलग्नं तनुभुवा त्रिधानद्धं देवी त्रिवलिलवली वल्लिबिरिव। गुरुत्वं विस्तारं क्षितिधरपतिः पार्वती निजात् नितम्बाताच्छिद्य त्वयि हरणरूपेण निदधे। अतस्ते विस्तीर्णः गुरुरयमशेषां वसुमतीं नितम्ब प्राग्भारः स्थगयति लघुत्वं नयति च। करीन्द्राणां शुण्ढान् कनककदली काण्डपटलीम् उभाभ्यामूरुभ्याम् उभयमपि निर्जित्य भवति। सुवृत्ताभ्यां पत्युः प्रणति कठिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विबुधकरिकुम्भद्वयमसि। पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्गेते विषमविशिखो बाढमकृत। यदग्रे दृश्यन्ते दशशरपलाः पादयुगली नखाग्रच्छत्मानः सुरमकुटशानैकनिशिताः। श्रुतीनां मूर्धानः ददति तव यौ शेखरतया ममाप्येतौ मातः शिरसि दयया देहि चरणौ। ययोः पाद्यं पातः पशुपतिजटाजूटतटिनी ययोर्लाक्षा लक्ष्मीः अरुणहरिचूडामणिरुचिः। नमो वाकं ब्रूमः नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते। असूयत्यद्यन्तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्केलितरवे। मृषा कृत्वा गोत्र स्खलनमथ वैलक्ष्यणमितम् ललाटे भर्तारं चरणकमले ताडयति ते। चिराधन्तः शल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वानैः किलिकिलितमीशानरिपुना। हिमानी हन्तव्यम् हिमगिरिनिवासैकचतुरौ निशायां निद्राणां निशिचरमभागो न विशदौ वरं लक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किम्। पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमटी कर्परतुलाम् कथं वा बाहुभ्याम् उपयमनकाले पुरभिता यदादायन्यस्तं दृशदि दयमानेन मनसा। नखैर्नाकस्त्रीणां करकमलसङ्कोचशशिभिः तरूणां दिव्यानां हसत इव ते चण्डिचरणौ। फलानि स्वसद्देभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिशमह्नाय ददतौ। तदाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् अमन्दं सौन्दर्य प्रकरमकरन्दं विकिरति। तवास्मिन्मन्दार स्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरण षट्चरणताम्। पधन्यासक्रीडा परिचयमिवारब्धुमनसः स्खलन्तस्ते कीलं भवनकलहंसा न जहति। अतस्तेषां शिक्षां सुभगमणिमञ्जीररणितः चलादाचक्षाणां चरणकमलं चारुचरिते। गतास्ते मञ्चत्वं द्रुहिण हरिरुद्रेश्वरभृतः शिवस्वच्छाया घटितकपट प्रच्छदपटः। त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरी शृङ्गारः रस इव दृशां दोग्धिकुतुकम्। अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीषाबाचित्ते दृशतु फलशोभाकुचतटे। भृशं तन्वी मध्ये पृथुरुरसि जारोह विषये जगत्रातुं शम्भोः जयति करुणा काचिदरुणा। कलङ्घः कस्तूरी रजनिकरबिम्बं जलमयम् कलाभिः कर्पूरैः मरकतकरण्डं निबिडितम्। अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरम् विधिर्भूयो भूयः निबिडयति नूनं तव कृते। पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्यामर्यादा तरलकरणानामसुलभाम्। तथा ह्येते नीताः शतमकमुखा सिद्धिमतुलाम् तव त्वारोपान्तः स्थितिभिरणिमाद्याभिरमराः। कलत्रं वैधात्रं कति कति भजन्तेन कवयः श्रियो देव्या को वा न भवति पथिकैरपि धनैः। महादेवं हित्वा तव सति सती नाम चरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः। गिरामाहुर्देवी द्रुहिण गृहिणीमागमविदो हरेः पत्नीं पद्मां हरसहचरीमद्रितनयाम् तुरीया कापि त्वं दुरधिगमनिःसीम महिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषी। कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्णेजनजलम्। प्रकृत्या मूकानाम् अपि च कविता कारणतया कदा दत्ते वाणी मुखकमलताम्बूलरसताम्। सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येन वपुषा। चिरं जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिज्ञम् रसयति रसं त्वद्भजनवान्। प्रदीपज्वालाभिः दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रो फलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधि सौहित्यकरणम् त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियम्। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवी नारायणि नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वरि। अन्यथा शरणं नास्ति त्वमेव शरणं मम, तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वरीम्। सर्वं श्रीजगदाम्बार्पणमस्तु। ॐ तत्सत्।